ऋणहत्यगणेशस्तोत्रं प्रारम्भम्। अथ स्तोत्रं सृष्ट्यैदौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनादप्रपूजितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। तारकस्य वधूत् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। शशिना कान्तिवृद्धद्यं पूजितो गणनायकः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। फालनाय स्वतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्र ऋणनाशं करोतु मे। इदं ऋणहरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यादारुन्मान्मुक्तकुबेरसम्पदं व्रजेत्। फडन्तोऽयं महामन्त्र सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं चिन्दिवरेण्यं हुं नं फट्। इमं मन्त्रं पठन्ते ततस्य शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मानं म्रियतां व्रजेत्। बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्यमावर्तनात् स म्यङ्वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। अधप्रयोगः। अस्य श्रीऋणहर्त्युगणपतिस्तोत्रमहामन्त्रस्य सदाशिवऋषिः अनुष्टुप्छन्दः श्रीऋणहर्त्युगणपतिर्देवता ग्लौं बीजं गं शक्तिः गं कीलकं सकलऋणनाशने जपे विनियोगः। करन्यासः। ॐ गणेशाङ्गुष्ठाभ्यां नमः। ॐ ऋणं छिन्दितज्जनीभ्यां नमः। ॐ वरेण्यं मध्यमाभ्यां नमः। ॐ हुं अनामिकाभ्यां नमः। ॐ नमः कनिष्ठाकाभ्यां नमः। ॐ फट्करतलकरपृष्ठाभ्यां नमः। षडङ्गन्यासः। ॐ गणेशहृदयाय नमः। ॐ ऋणं छिन्दि शिरसे स्वाहा। ॐ वरेण्यं शिखायै वषट्। ॐ हुं कवचाय हुं। ॐ नमः नेत्रत्रयाय वौषट्। ॐ फट् अस्त्राय फट्। ध्यानं। सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेव्यै परिसेव्यमानं सिद्ध्यर्युतं तं प्रणमामि देवं। लमित्यादि पञ्चपूजामन्त्रः। ॐ गणेशऋणं छिन्दिवरेण्यं हुं नं फट्। इति श्रीकृष्णयायलतन्त्रे उमामहेश्वरसंवादे ऋणहर्त्युगणेशस्तोत्रं समाप्तम्।